नारायणीयं दशकं टेन् सृष्टिपेदं सर्वत्र गोविन्दा। गो गोविन्द गोविन्द वैकुण्ठवर्तितफलोदभवत्प्रसादाद् अम्भोजयो निरसृजत् किल जीवदेहान् शाशूनि भूरुहमयानि तदातिरश्चां तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविको अज्ञानवृत्तिमिति पञ्चविदां ससृष्ट्वा उत्तामतामसपदार्थविदानदूनः तेने द्वदीयशरणस्मरणं विशुद्ध्यै तावत् ससर्जनमनसा सनन्तं भूयः सनादनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानी तावत् प्रकोपमुदितं प्रतिरिन्ददोस्य भ्रूमत्यतो जनिमृढो भवदे गदेशः नामानि मे कुरुपदानि चहाविरिञ्चेति आदौ रुत किल तेन सरुत्र नामा एकादशाह्वयदया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताश्च तत्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्रजाविरचनाय च सादरं तम् रुत्रापि सृष्टभयदा कृतिरुद्रसङ्ग सम्पूर्यमाणभुवनत्रयपीदचेताः मामाः प्रजासृजतपश्चरमङ्गलायेति आचष्टतं कमलभोर्भवदीरिदात्मा तस्यातसर्गरसिकस्य मरीचिरद्रिः तत्रा गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत बृहुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्कृदा सह धर्मादिकानभिसृजन्नदकर्दमं च वाणीं विदाय विधिरङ्गज सङ्गुलोऽभूत् त्वद्भोतितैः सनकदक्षमुखैस्तनूजैः उत्पोदितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवगान् अपि सर्वविद्याः कुर्वन्निजाननगणाश्चदुरानोऽसौ पुत्रेषु तेषु विनिदाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदां भुजमाश्रितोऽभूत् जानन्नुपायमतदेगमजो विभज्य स्त्रीपुंस भावमभजन्मनुतत्त्वदूप्यां ताप्यां च मानुषकुलानि विवर्तयस्त्वं गोविन्दमारुदपुरेश परुन्तिरोगान् सर्वत्र गोविन्दनामसङ्गकीर्तनं गोविन्द गोविन्द